हमारे कार्यक्रमाలు వీక్షించడం ద్వారా విగ్రహంలో సాక్షాత్ పరమేశ్వరుడు హోమాది కార్యక్రమాలు జరుగుతాయి. ముఖ్యము పరమేశ్వర అనుగ్రహంతో పాటుగా ఆ మృత్యుంజయుడు సాక్షాత్ మృత్యుంజయుడు పరమేశ్వర స్వరూపమే. ఆ మృత్యుంజయ హోమం ద్వారా మన శరీరంలో ఉన్న ప్రతి అవయవము కూడా ఎటువంటి అనారోగ్య పాలు కాకుండా సంపూర్ణ ఆరోగ్యాన్ని హోమాది కార్యక్రమాన్ని ప్రారంభించడం జరుగుతుంది. కాబట్టి ఈ హోమాది కార్యక్రమాన్ని వీక్షించడం ద్వారా అంటే చూడడం ద్వారా కూడా మన జాతక రీత్యా ఉన్నటువంటి సమస్త దోషాలని కూడా పోతాయి. కాబట్టి అటువంటి హోమాది కార్యక్రమాలు ఇప్పుడు ప్రారంభించడం జరిగింది. భక్తులందరూ కూడా ఆలయానికి చేసి ఈ హోమాది కార్యక్రమాలు వీక్షించాల్సిందిగా కోరుతారు. ओम नमो भगवते दक्षिणामूर्ते मह्यामेदां प्रयच्छ स्वाहा दक्षिणामूर्ते नमः। ओम नमो भगवते दक्षिणामूर्ते मह्यामेदां प्रयच्छ स्वाहा स्वाहा ओम नमो दक्षिणामूर्ते नमो भगवते दक्षिणामूर्ते मह्यामेदां प्रयच्छ स्वाहा दक्षिणामूर्ते नमः। नमो भगवते दक्षिणामूर्ते मह्यामेदां नमः। अवधूताय नमः तन्नो दत्त प्रचोदयात् स्वाहा प्रधान होमयस्य स्मृत्यादि नामोक्षतमो होमक्रियादिशो नमन्ये सत्यावन्ये नमच्युतो क्रियाहीनं भक्तिहीनं परमेश्वरादि आर्तो नदरसुदे मयाकृतेन महाशिवरात्रिपर्वदिने संध्यासमये रुद्रहोमा मृत्युञ्जय आदित्यादि नवग्रह हवन प्रारंभ समये होम कार्यक्रमादि संपूर्ण निर्विघ्न प्रसाद सिद्ध्यर्थं प्रथमः प्रधान होमेन भगवान् सर्व आत्मया हेतु सर्वं परमेश्वरार्पणमस्तु। देवयन् भुवनचन् स्वाहा सूर्यग्रहाय नमः कृष्णरत्नवर्तमानं वेदेन समत्यञ्जाय हृदये देवयन् भुवनचन् स्वाहा सूर्यग्रहाय नमः कृष्णरत्नवर्तमानं वेदेन समत्यञ्जाय हृदये देवयन् भुवनचन् स्वाहा ग्रहाय नमः कृष्णरत्नवर्तमानं जय हृदय जोड़ा देना देवयन् भुवनचन् स्वाहा ग्रहाय नमः कृष्णरत्नवर्तमानं वेदेन समत्यञ्जाय हृदये जोड़ा देना देवयन् भुवनचन् स्वाहा ग्रहाय नमः कृष्णरत्नवर्तमानं वेदेन समत्यञ्जाय हृदये जोड़ा देना देवयन् भुवनचन् स्वाहा ग्रहाय नमः कृष्णरत्नवर्तमानं वेदेन समत्यञ्जाय हृदये जोड़ा देना देवयन् भुवनचन् स्वाहा ग्रहाय नमः कृष्णरत्नवर्तमानं देवयन् भुवनचन् स्वाहा सूर्यग्रहाय नमः राजा सावका मामल वेशेत्मन समक्यंजा हेरे सविलार्थेना देवया आदि भवानाय स्वाहा सूर्यग्रहाय नमः कृष्णरत्नवर्तमानं वेदेन समत्यञ्जाय हृदये जोड़ा देना देवयन् भुवनचन् स्वाहा सूर्यग्रहाय नमः राजा सावका मामल वेशेत्मन समक्यंजा हेरे सविलार्थेना देवया आदि भवानाय स्वाहा सूर्यग्रहाय नमः कृष्णरत्नवर्तमानं सूर्यग्रहाय नमः अग्निं दोतुंगुणे महेहोतारं विश्ववेदसो अस्य यज्ञस्य सर्वस्वाहा सूर्यग्रहस्य अधिदेवता अग्नये नमः रुद्राय प्रदेशे मेरुष्टमाय रंगिते वोदे मधुपुरे देवता रुद्राय नमः सूर्यार्ष्ये संप्राप्ते सूर्यहोम अंचकारे सूर्यहोम प्रवक्ष्यामि आत्मवीर अभिजाते
सूर्यग्रहाय इदं नमः अधिदेवता प्रत्युदेवता सहित सूर्यग्रहाय स्वाहा सूर्यग्रहाय इदं नमः चंद्रविश्वे देवाय नाम ससित स्वाहा नमः ससित स्वाहा वज्रः स्वाहा केवल्य विषय विष्टाभूते धर्म सरेता वैख्या जतार विश्वे देवाय नाम ससित स्वाहा भद्रग्रहाय नमः वज्रः स्वाहा केवल्य विषय विष्टाभूते धर्म सरेता वैख्या जतार विश्वे देवाय नाम ससित स्वाहा भद्रग्रहाय नमः वज्रः स्वाहा केवल्य विषय विष्टाभूते धर्म सरेता वैख्या जतार विश्वे देवाय नाम ससित स्वाहा भद्रग्रहाय नमः वज्रः स्वाहा केवल्य विषय विष्टाभूते धर्म सरेता वैख्या भद्रग्रहाय स्वाहा भद्रग्रहाय नमः उद्भव्य स्वाहा केवल्य विष्टा भूते सकलजयधा वैख्या अस्मृतस्य जतार विश्वे देवाय नाम ससित स्वाहा भद्रग्रहाय नमः गुरुग्रहाय नमः स्वाहा
कात्यायनाय विद्महे कन्याकुमारी धीमहि तन्नो दुर्गे प्रचोदयात् स्वाहा दुर्गाय नमः कात्यायनाय विद्महे कन्याकुमारी धीमहि तन्नो दुर्गे प्रचोदयात् स्वाहा दुर्गाय नमः कात्यायनाय विद्महे कन्याकुमारी धीमहि तन्नो दुर्गे प्रचोदयात् स्वाहा दुर्गाय नमः कात्यायनाय विद्महे कन्याकुमारी धीमहि तन्नो दुर्गे प्रचोदयात् स्वाहा दुर्गाय नमः कात्यायनाय विद्महे कन्याकुमारी धीमहि तन्नो दुर्गे प्रचोदयात् स्वाहा दुर्गाय नमः क्षमक्षसूलमक्षरं काशिका पुराधिनाथ कालभैरवं भजे स्वाहा शूलटङ्कपाशदण्डपाणमादिकारणं श्यामकायमादिदेवमक्षरं निरामयम् हेमविक्रमं प्रभुं विचित्रताण्डवप्रियं काशिका पुराधिनाथ कालभैरवं भजे स्वाहा मुक्तिदायकं प्रशस्तचारुविग्रहं भक्तवत्सलं स्थितं भूतसङ्गनायकं विशालकीर्तिदायकं काशीवासिलोकपुण्यपापशोधकं विभुं नीतिमार्गकोविदं पुरातनं जगत्पतिं काशिकापुराधिनाथ कालभैरवं भजे स्वाहा कालभैरवाष्टकं पठन्ति ये मनोहरं ज्ञानमुक्तिसाधकं विचित्रपुण्यवर्धनम् शोकमोहलोभदैन्यकोपतापनाशकं ते प्रयान्ति कालभैरवाङ्घ्रिसंनिधं ध्रुवं स्वाहा सुभद्रिकां काम्पीलवासिनीं स्वाहा श्रीमाभूताः सहस्रार्धो भागवस्वाहेतय स्वाहा क्षेत्रबालकाय समीहा सेततो नो भाइन्द्रोषमित्रो प्रजाभ्यो भाइनपुषुभ्य स्वाहा यते स्वान्तर्गमेतयोऽन्यं श्रीमाभूताः यादेवी सर्वभूतेषु मातृरूपेण संस्थिताः नमस्ते नमो स्वाहा षष्ठीदेवतायै नमः श्रीमाता श्रीमहाराज्ञे श्रीमत्सिंहासनेश्वरे चिदग्निकुण्डसम्भूता देवकार्ये समुद्धता स्वाहा देव्यै नमः देव्यै च विद्महे ब्रह्मवत्यै च तन्नो वाणी प्रचोदयात् स्वाहा
षष्ठी देवताय नमः प्रथमं शैलपुत्रे च द्वितीयं ब्रह्मचार्ये तृतीयं चन्द्रघण्टेति चतुर्थेति चतुर्थं पञ्चमं शरणमादेति षष्ठं चतुर्मुखारात्रेति महागौरीदासमं सिद्धिदात्रे च नवदुर्गा पादयोः चंदनं समर्पयामि अलंकारार्थाय मे अक्षरान् समर्पयामि देवताय नमो नमः ध्यान आवाहनादि षोडशोपचार पूजां समर्पयामि नैवेद्यानेन परिकल्प्य पूर्णस्य पूर्णमादाय पूर्णमेवावशिष्यते पूर्णाहुतिमुत्तमां जुहोति